अद्यतन पञ्चाङ्गम् विश्वावसु संवत्सरः दक्षिणायनं शरदृतुः भाद्रपदमासः कृष्णपक्षः अष्टमी मृगशीर्षनक्षत्रं रविवासरः सूक्तिः जननी जन्मभूमिश्च स्वर्गादपि गरीयसी Mother and motherland are superior to heaven. Lord Rama said this to Lakshmana after conquering Lanka. अद्यतन कथा बुद्धिमान् बालकः कश्चित् बालकः अस्ति तस्य नाम सुरेशः एकदा सुरेशः नगरं गच्छति शिरस्त्राणि क्रीणाति तेषां विक्रयणार्थं गच्छति मार्गे वनमस्ति सुरेशः श्रान्तः भवति सः वृक्षस्य अधः उपविशति शिरस्त्रपेटिकां पार्श्वे स्थापयति तत्र एव निद्रां करोति तत्र केचन वानराः सन्ति ते क्रीडन्ति फलानि खादन्ति च एकः वानरः सुरेशस्य समीपम् आगच्छति अन्ये वानराः अपि सुरेशस्य समीपम् आगच्छन्ति एकवानरः शिरस्त्रं स्वीकरोति शिरसि धरति अन्ये वानराः अपि शिरस्त्राणि धरन्ति वृक्षे उपविशन्ति सुरेशः जागृतः भवति पुरतः पश्यति एकं शिरस्त्रमपि नास्ति सः वानरान् पश्यति शिरस्त्राणि तत्र सन्ति सः दण्डं दर्शयति वानराः वृक्षशाखाः दर्शयन्ति सुरेशः शिलाखण्डं क्षिपति वानराः फलानि क्षिपन्ति सुरेशः उपायं करोति वानराः अनुकरणशीलाः इति सः जानाति सः स्वकीयं शिरस्त्रम् अधः क्षिपति सर्वेऽपि वानराः शिरस्त्राणि क्षिपन्ति सुरेशः सर्वाणि सङ्गृह्णाति शीघ्रं सन्तोषेण गच्छति कथा अवगता वा प्रश्नाः बालकस्य नाम किम् बालकस्य नाम किम् सः कानि क्रीणाति सः कानि क्रीणाति सः वृक्षस्य अधः उपविश्य किं करोति सः वृक्षस्य अधः उपविश्य किं करोति वानराः किं कुर्वन्ति वानराः किं कुर्वन्ति अन्ते सुरेशः किम् उपायं करोति अन्ते सुरेशः किम् उपायं करोति धन्यवादः